ओम शांती परम परम महाशांति। शुभम भवतु। पवित्र श्री गणपति अथर्वशीर्ष का पाठ। गणेश जी की आराधना बहुत मंगलकारी मानी जाती है। उनके भक्त विभिन्न प्रकार से उनकी आराधना करते हैं। अनेक श्लोक स्तोत्र जाप द्वारा गणेश जी को मनाया जाता है। इनमें से गणपति अथर्वशीर्ष का पाठ विशेष कल्याणकारी है। प्रतिदिन प्रातः शुद्ध होकर इस पाठ करने से गणेश जी की कृपा अवश्य प्राप्त हो जाती है। श्री गणपति अथर्वशीर्षम। हरिओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिद्वं ब्रह्मासि त्वं साक्षादात्मासि नित्यमोच्मि ऋतुमोच्मि सत्यमोच्मि औतमं वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवाणुषाणम् अवशिषम् अवपच्छदाता उपरस्ताता उत्तराताता दक्षिणताता उच्छोर्ध्वताता उद्धराताता सर्वतमां पायि पायि समन्ताता तुम वाङ्मयस्तुम चिन्मयः तुम आनंदमयस्तुम ब्रह्मः तुम सच्चिदानंद द्वितीयस्तुम प्रत्यक्षं ब्रह्मासि तुम ज्ञानमयमय विज्ञानमयसि सर्वं जगदिदं तत्त्व जायते सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं त्वलयमेशसति सर्वं जगदिदं त्वप्रत्यति तुम भूमिरापय नलिनुभा तुम चत्वारि वाक्पदान् तुम गुणत्रयातीता तुम देहत्रयातीता तुम अवस्थत्रयातीता तुम देहत्रयातीता तुम कालत्रयातीता तुम मूलधारस्य दिवसि नित्यं तुम शक्तित्रयात्मका तुम योगिनो ध्यान्ति नित्यं तुम ब्रह्मा तुम विष्णुस्तम रुद्रसम इंद्रसम अग्निस्तम वायुस्तम सूर्यस्तम चंद्रमास्तम ब्रह्मपूर्व स्त्रम गणादिं पूर्वमुच्चार्यं वर्णादिं तदनन्तरं मनुस्वरः परतरः हृदयं दुल्सितं तारेण रुद्धमेततो मनुस्वरूपं गकार पूर्वरूपं कारो मध्यरूपं मनुस्वारचन्द्ररूपं बिन्दुरुत्तरूपं नादा संधानं सहित संध्या शैष गणेश विद्या गणपुरुषा निचुरिद्र गायत्री चंदा गणपति देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारिणं रदं च वर्धमस्ते विवणं मूषकद्विजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धहल्पिङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पितं देवं जगत्कारणं मूषितम् आविर्भूतं च सृष्ट्यादि प्रकृते पुरुषात् परम् एवं ध्यायते नित्यं स योगी योगिनं वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तस्तु लम्बोदराय एकदन्ताय विघ्नाशिने शिवसुताय वरदमूर्ते नमः एतदथर्वशीर्षा योदितस्य ब्रह्मोभयः कल्पत् सर्वतः सर्वविघ्नबाधत् सर्वथा सुखमेदत् स पञ्चमहापापात् प्रमुच्यते सायं धियान विस्मृतं पापं नाशयति प्रातर्धियान रात्रिकृतं पापं नाशयति सायं प्रातः प्रायुज्यो न पापः भवति सर्वत्र धियान प्रयुज्नो भवति धर्मार्थकामोक्षं च विन्दति इदमथर्वशीर्षेण देयं यदि मोदशत् पापयान भवति सहस्रवर्धनाति यं यं कामति तदं तम्नेन साधते अनेन गणपति विभजित स्वाग्मि भवति चातुर्थमणिशं जप्ति स विद्यवान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवाद्यवरं विद्यातनं विद्कदाश्नेति यो ध्रुवकारी ज्योति स वैश्वपमो भवति यलार्जति स ऐश्वान् भवति स मेधावान् भवति मोदक सहस्रेण जति स वाञ्छित फलमाप्नोति या साध्यस्मित् विरजति सर्वं लभते अष्टो ब्राह्मणः समिग्रहीतो सूर्यवर्चस् भवति सूर्यग्रहमाणतां प्रतिमासन् गुहा जप्तसितो मन्त्रो भवति महाविघ्नात् प्रमुचित महादोषात् प्रमुचित महापापात् प्रमुचित सर्वविधो भवति एवं वेद इत्युपनिषद एवं वेद इत्युपनिषद ओम अथर्ववेदे गणपते उपनिषदत् समाप्तम् ओम सहनावतु सौनो भुनक्तु सविरं कर्वावहै तेजस्विनावधीमस्तु मा विद्विषां शांति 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 शांति। श्री गणपति अथर्वशीर्षम। हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलिद्वं ब्रह्मासि त्वं साक्षादात्मासि नित्यमोच्मि ऋतुमोच्मि सत्यमोच्मि अवतोमं वक्तारमो श्रोतारमो दातारमो धातारमो अणुषाणमो शिशमो वच्छतातो पुरस्तातो उत्तरातातो दक्षिणतातो छोद्वतातो उद्धरातातो सर्वतोमां पाहि पाहि समन्तातो वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्मयः त्वं सच्चिदानन्दद्वितीयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं त्वलयमेशसति सर्वं जगदिदं त्वप्रत्ययति त्वं भूमिरापय नलो त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारसि देवसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यान्ति नित्यं त्वं ब्रह्मः त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मपूर्वासुरं गणादिं पूर्वमुच्चारं वर्णादिं तदनन्तरमनुस्वरः परतरः हृदयन्दुल्सितं तारेण रुदमिततो मनुस्वरूपं गकारपूर्वरूपं अकारमध्यरूपं अणुस्वरचन्द्ररूपम् इन्दुरुत्ररूपं नादासन्धानं सहित संध्या शैष गणेश विद्या गणपुरुषा निचरिद्र गायत्री चंदा गणपति देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्रं पाशमं कुशधारिणम् रदं च वर्धमस्ते विवणं मूषकद्विजनं राक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धहल्पिङ्गं राक्तपुष्पै सुपूजितं भक्तानुकम्पितं देवं जगत्कार्यं मूर्छितम् आविर्भूतं च सृष्ट्यादि प्रकृते पुरुषात् प्रमेयं ध्यायते नित्यं स योगी योगिनं वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते लम्बोदराय एकदन्ताय विघ्नाशिने शिवसुताय वरदमूर्ते नमः एतदथर्वशीर्षा योदितस्य ब्रह्मोभयकल्पः सर्वतः सर्वविघ्नबाधः सर्वतः सुगमेतस्य पञ्चमहापापात् प्रमुच्यते सायं ध्यान दिवसकृतं पापं नाशयति प्रातर्ध्यान रात्रिकृतं पापं नाशयति सायं प्रातः प्रायुज्यो न पापो भवति सर्वत्र ध्यान प्रयुज्नो भवति धर्मार्थ
धर्मार्थकामोक्षं च विन्दति इदमथर्वशीर्षान् देयं योधिमोहदसत्स पापीयान् भवति सहस्रवर्तनात् यं यं कामधेत तं तं नयन साधयेत अनेन गणपति विभजित वाग्मी भवति चातुर्तमण संजप्ति स विद्वान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादो ब्रह्मविदातन विभेति कदाचिनाति यो ध्रुवकारी ज्योति स वैश्वपमो भवति अलार्य ज्योति स ऐश्वान् भवति स मेधावान् भवति मोदक सहस्रेण यस्य वाञ्छित फलमाप्नोति यः साध्यस्मिद्भिरजत् सर्वं लभते अष्टब्राह्मणाः सम्यग्रहीतो सुरवर्चस् भवति सूर्यग्रहमाणदां प्रतिमासं जप्ता सिद्धमन्त्र भवति महाविघ्नात् प्रमुचिते महादोषात् प्रमुचिते महापापात् प्रमुचिते सर्वविध भवति एवं वेदे इत्युपनिषदो ओं सहनावतु सोनगुणोक्तु सविरं कर्वावे तेजस्विनावधिमस्तु मा विद्विषां शांति शांति शांति। श्री गणपति अथर्वशीर्षम् हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वं केवलं कर्तासि त्वं केवलं धर्तासि त्वं केवलं हर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मसि नित्यमश्नुरु त्वमश्मि सत्यमश्मि त्वं वक्तारम् औश्रोतारमो दातारमो दातारमो वाणुषाणमो शिशुमो वच्यत पुरस्तात् उत्तरात् दक्षिणात् चोर्ध्वात् उद्रातात् सर्वतमं पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयः त्वं ब्रह्मः त्वं सच्चिदानन्दद्वितीयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं त्वलयमेष्यसति सर्वं जगदं तो प्रत्यदि तुम भूमिरापणोनुभा तुम चत्वारि वाक्पदान तुम गुणत्रयादिथा तुम अवस्थात्रयादिथा तुम देहत्रयादिथा तुम कालत्रयादिथा तुम मूलधारसि देवसि नित्यं तुम शक्तित्रयात्मका तुम योगिनो देहान्ति नित्यं तुम ब्रह्म तुम विष्णु सम रुद्र सम इंद्र सम अग्नि सम वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्त्वं गणाधिं पुर्यमुच्चारं वर्णाधिं तदन्त्र मनुस्वरः परतरः अर्धन्दुल्चितं तारेण रुद्धमेतदौ मनुस्वरूपं गकारपूर्वरूपम् अकारमध्यरूपं मनुस्वारचन्द्ररूपं बिन्दुरूपं नादा संधानं चैतसन्धिः सैष गणेश विद्या गणपुरुष निश्चिरुद्र गायत्री छन्दा गणपति देवता ओं गणपति नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुरस्तं पाशमुकुशधारिं मृदं चोर्दमस्ति विपणं मुषग्दुजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालुप्तिङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवं जगत्कारमूर्छितम् आविर्भूतं च सृष्टादि प्रकृतिपुरुषात्परम् एवं ध्यायते नित्यं स योगी योगी नमो नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशिने शूरसुताय वरदमूर्ते नमः श्री वरदमूर्ते नमः एतदर्थविशेषाय योदिते स ब्रह्मभूयः कल्पते सर्वविघ्नबाधः सर्वथा सुगमेतत् स पञ्चमहापापात् ब्रह्मचित् सायं ध्यान दिवसकृतं पापं नाशयति प्रातर्ध्यान रात्रिकृतं पापं नाशयति सायं प्रथा प्रयोजनं पापं भवति सर्वाद्रध्यान भग्न भवति धर्मार्थिकामोक्षं च विन्दति इदमथर्वशीर्षान् देयं योधिमोदस्य पापयान् भवति सहस्रवदनादि यं यं कामति तदं तं साधयतानेन गणपति विवेचित स्वाग्मि भवति चातुर्थमणि संजप्ति स विद्यवान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादे वरं विद्यातन विपति कदाचिनिति यो ध्रुवकार योजति स वैश्वपमो भवति अलार्यते स ऐश्वान् भवति मेधावान् भवति मोदक सहस्रेण यत् स्वाञ्छित फलमाप्नोति यः साध्यत् मिद्भिर्यजति सर्वं लभते अष्टब्राह्मणाः सम्यग्रहीतो सूर्यवर्चस् भवति सूर्यग्रहमाणदां प्रतिमासनिगुहा जप्ता सिद्धमन्त्रो भवति महाविघ्नात् प्रमुचिते महादोषात् प्रमुचिते महापापात् प्रमुचिते सर्वविध भवति एवं वेद इत्युपनिषदो ओं सहनावतु सोनगुणोक्तु सविरं कर्वावहै तेजस्विनावधिमस्तु मा विद्विषां शांति शांति शांति। श्री गणपति अथर्वशीर्षम् हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यमच्मुरुतमच्मि सत्यमच्मि औतमं वक्तारम् औश्रोतारम् उदातारम् उदातारम् वाणुषाणम् शिशम् औपच्छदातौ पुरस्तात् उद्रातात् दक्षिणात् चोर्ध्वात् उद्रातात् सर्वतमं पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्मः त्वं सच्चिदानन्दद्वितीयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोमय विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं त्वलयमेष्यसति सर्वं जगदिदं त्वप्रत्यदि त्वं भूमिरापणोनुभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीता त्वं अवस्थात्रयातीता त्वं देहत्रयातीता त्वं कालत्रयातीता त्वं मूलधारसि देवसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो देहान्ति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रसमिन्द्रसम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्त्वं गणाधिं पूर्वमुच्चारं वर्णाधिं तदन्तरमनुस्वरा परतरार्धन्दुल्सितं तारेण रुद्धम् एतदौ मनुस्वरूपं गकारपूर्वरूपम् अकारमध्यरूपं मनुस्वारि चन्द्ररूपं बिन्दुरुद्रूपं नादासन्धानं सहितसन्ध्या शैष गणेश विद्या गणपुरुष निश्चिरुद्र गायत्री चन्दा गणपति देवता ओं गणपति नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमुकुशधारिणं मृदं चोर्दमस्ते विपणं मुषग्दुजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालुप्तिङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनं देवं जगत्कार्यमूर्छितं अविर्भूतं च सृष्टादि प्रकृतिपुरुषात् प्रमेयं ध्यायते नित्यं स योगी योगी नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते स्फुरम्बुद्राय एकदन्ताय विघ्नाशिने शिवसुताय वरदमूर्ते नमः श्री वरदमूर्ते नमः एतदर्थर्वशेषाय योदिते स ब्रह्मभूयः कल्पते सर्वविघ्नबाधते सर्वतः सुखमेतत् स पञ्चमहापापात् प्रमुच्यते सायं ध्यानवस्कृतं पापं नाशयति प्रातर्ध्यान रात्रिकृतं पापं नाशयति सायं प्रातः प्रायोज्यो पापो भवति सर्वात्र ध्यानपविघ्नो भवति धर्मार्थिकामोक्षं च विन्दति इदमथर्वशीर्षान् देयं यदि मोहदसति स पापीयान् भवति सहस्रवर्तनात् यं यं कामधेत तं तं नयन साधयेत् अनेन गणपति विवेचित स्वाग्मि भवति
चातुर्थमणशंजप्ति सविधवान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादे वरं विभति कदाचित् यो ध्रुवकारयुक्त वर्षपमो भवति अलार्जति सैश्वान् भवति समेधावान् भवति मोदसहस्रेण चित्स्वाञ्चित् कुलमाप्नोति यः साध्यस्मिन् विरजति सर्वं लभते अष्टो ब्राह्मणः सम्यक् ग्रहीत्वा सूर्यवाचस् भवति सूर्यग्रहमाणदां प्रतिमा सन्निगुहा जप्तसिद्धमन्त्र भवति महाविघ्नात् ब्रह्मचित् महादोषात् ब्रह्मचित् महापापात् ब्रह्मचित् सर्वविध भवति एवं वेद इत्युपनिषदो एवं वेद इत्युपनिषदो सणाउत्सवनो भुनक्तु सविरं कर्वावे तेजस्विनावधिमस्तु महाविदुषा ओम शांति शांति शांति। श्री गणपति अथर्वशीर्षम हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यमच्मि सत्यमच्मि औतमं वक्तारमो शोधारमो दातारमो दातारमो वाणुषाणमो शिशम् औपच्छतौ पुरस्तातौ उदरातातौ दक्षिणतातौ चोर्ध्वतातौ उदरातात सर्वतमां पाहि पाहि समन्तातो वाङ्मय संजिन्मयः त्वम् आनन्दमय ब्रह्मः त्वं सच्चिदानन्दोदयस्त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं त्वयलयमय सति सर्वं जगदिदं त्वं प्रत्ययति त्वं भूमिरापनलिलोभः त्वं चत्वारि वाक्पदान् त्वं गुणत्रयातीता त्वम् अवस्थित्रयातीतः त्वं देहत्रयातीता त्वं कालत्रयातीता त्वं मूलधारसिद्धिवसि नित्यं त्वं शक्तित्रयात्मका त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वस्त्वं गणादिं पूर्वमुच्चार्य वर्णादिं तदन्त्रम् अनुस्वरः परतरः अर्धेन्दुल्सितं तारेण रुद्धम् एततो मणिस्वरूपं गकार पूर्वरूपम् अगारो मध्यरूपम् अनुस्वारचन्द्रूपं मेन्दुरुद्रपं नादः सन्धानं सह सहिता संध्या शैषा गणेश विद्या गणपुरुषाणि चरित्र गायत्री चन्दा गणपति देवतां गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो हन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं भूषितारिं मृदं चोर्दमस्य विवणं मुषुद्विजनं रक्तं लम्बोदरं शूर्पकणकं रक्तवासं रक्तगन्धालुप्तिङ्गं रक्तपुष्पै सुविजितं भक्तानुकम्पिनं देवं जगत्कारं मूषितम् आविर्भूतं च सृष्टादे प्रभृत्य पुरुषात्परम् एवं ध्यायते नित्यं स योगी योगिनामो नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नाशने शिवसुतावरद्मूर्ते नमः एतदर्थर्वशीषा योदित स ब्रह्मभूयाकल्पति सर्वदा स सर्वविघ्नवादत सर्वथा सुगमेतते स पञ्चमहापापात् प्रमुचित सायं ध्यान दिवसकृतं पापं नाशयति प्रातर्ध्यान रात्रिकृतं पापं नाशयति सायं प्रातः प्रायोजन पाप भवति सर्वत्र ध्यान भवति धर्मार्थिकामुक्षं च वन्दति इदमथर्वशीषान् देयं योधि मोदसत्स पापयान् भवति सहस्रवर्तनात् यं कामति तं तमनेन साधयतानेन गणपति भविष्यति स्वाग्निबोध चातुर्थमण संजप्ति सविधवान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादिवरं विदात् निदाश्नति यो ध्रुवकारयुज्यति सवर्षपमो भवति अलार्जति सैश्वान् भवति समेधवान् भवति मोदसहस्रेण चित्स्वाञ्चित् कुलमाप्नोति असाध्यस्मिन् विरजति सर्वं लभते अष्टो ब्राह्मणः सम्यक् ग्रहीत्वा सूर्यवर्चस् भवति सूर्यग्रहमाणदां प्रतिमा सन्निगुहा जप्तसिद्धमन्त्रो भवति महाविघ्नात् प्रमुचिते महादोषात् प्रमुचिते महापापात् प्रमुचित सर्वविध भवति एवं वेद इत्युपनिषदो ओम सणावतु सनो भुनक्तु सविरं कर्वावे तेजस्विनावधिमस्तु महाविद्विषा ओम शांति शांति शांति। श्री गणपति अथर्वशीर्षम हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यमच्मि ऋतमच्मि सत्यमच्मि त्वं भक्तारम् अवश्रोतारमो दातारमो दातारमो वाणुषाणमो शिशमो अवच्छतौ पुरस्तातौ उत्तरातातौ दक्षिणतातौ चोर्ध्वतातौ उद्धरातात् सर्वतमां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्मः त्वं सच्चिदानन्दोदितस्त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं सति सर्वं जगदिदं त्वं प्रत्ययति त्वं भूमिरापनलिलोभः त्वं चत्वारि वाक्पदान् त्वं गुणत्रयातीतः त्वम् अवस्थित्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारसिद्धिवसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्म त्वं विष्णुः त्वं रुद्रः इन्द्रः अग्निः वायुः सूर्यः चन्द्रमाः ब्रह्मपूर्वः गणादिं पूर्वमुच्चार्य वर्णादिं तदन्त्रम् अनुस्वरः परतरः अर्धेन्दुल्सितं तारेण रुद्धम् एततो मणिस्वरूपं गकार पूर्वरूपम् अगारो मध्यरूपम् अनुस्वारचन्द्रूपं मेन्दुरुद्रूपं नादः सन्धानं सहितसन्ध्या शैष गणेश विद्या गणपुरुषाणि चरित्र गायत्री चन्दा गणपति देवतां गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो हन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं भूषितारिं मृदं चोर्दमस्य विवणं मूषकद्विजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालुप्तिङ्गं रक्तपुष्पै सुविजितं भक्तानुकम्पिनं देवं जगत्कारं मूषितम् आविर्भूतं च सृष्टादे प्रकृतिपुरुषात् परमेवं ध्यायते यो नित्यं स योगी योगिनामो नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नाशने शिवसुतावरद्मूर्ते श्रीवरद्मूर्ते नमः एतदर्थर्वशीषा योदित स ब्रह्मभूया कल्पति सर्वदा सर्वविघ्नबाधित सर्वथा सुखमेतत् स पञ्चमहापापात् प्रमुचित सायं ध्यान दिवसकृतं पापं नाशयति प्रातर्ध्यान रात्रिकृतं पापं नाशयति सायं प्रातः प्रायोजन पाप भवति सर्वत्र ध्यान भवति धर्मार्थिकामोक्षं च वन्दति इदमथर्वशीषान् देयं योधि मोदस्य पापयान् भवति सहस्रवर्तनादि यं कामदित तं तमनेन साधयतानेन गणपति विचित् वाग्मि भवति
चातुर्थवर्णसंजप्ति सविधवान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादवरं विदातं दाशनति यद्रुवकारयुक्तसवर्षपम भवति अलार्जति सैश्वान् भवति समेधवान् भवति मोदकसहस्रणे च स्वाञ्चितुलमाप्नोति यः साध्यस्मिद्ग्रहे सर्वं लभते अष्टो ब्राह्मणाः सम्यग्रहीत्वा सूर्यवर्चस्सु भवति सूर्यग्रहमाणिदं प्रतिमासनिगुहा जप्तसिद्धमन्त्र भवति महाविघ्नात् प्रमुचित महादोषात् प्रमुचित महापापात् प्रमुचित सर्वविध भवति एवं वेद इत्युपनिषदं सनावतु सोनवनोक्तु सविरं कर्वा वे तेजस्विनावधिमस्तु महाविद्विषां शांति शांति शांति। श्री गणपति अथर्वशीर्षं हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यमच्मरुतुमच्मि सत्यमच्मि त्वं भक्तारमो श्रोतारमो दातारमो धातारमो वाणुषाणमो शिष्यमो बच्चदातौ पुरस्तातौ उत्तरातौ दक्षिणदातौ औचोर्ध्वतौ उद्धरातौ सर्वतमां पायि पायि समन्ता त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्मः त्वं सच्चिदानन्दद्वितीयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वं जायते सर्वं जगदिदं तत्त्वस्तस्यति सर्वं जगदिदं त्वलयमेष सर्वं जगदिदं त्वं प्रत्ययति त्वं भूमिरापयणलोभः त्वं चत्वारि वाक्पदान् त्वं गुणत्रयातीतः त्वं महौस्त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारस्य द्वयस्य नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो देहान्ति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वं गणादिं पूर्वमुच्चारं वर्णादिं तदन्त्रमनुस्वरः परतरः अर्धन्दुल्सितं तारं रुद्धमेतदौ मनुस्वरूपं गकारपूर्वरूपं अकारमधुरूपं मनुस्वरचन्द्रूपं बिन्दुरुत्रूपं नादः सन्धानं सहितसन्धिः शैषा गणेश विद्या गणपुरुषाणि चरित्र गायत्री चंदा गणपति देवता ओम गणपति नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्रं पाशमुं कुशधारं मृतं च वर्धमस्ते विबणं मूषकद्विजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालुप्तिङ्गं रक्तपुष्पाय सुपूजितं भक्तानुकम्पिनं देवं जगत्कारं मूषितम् आविर्भूतं च सृष्टादिपति पुरुषात् परमेवं ध्यायते नित्यं स योगी योगिनामुरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तस्तु लम्बोदराय एकदन्ताय विघ्नाशिने शूस्ताय वरदमूर्ते नमः श्रीवरदमूर्ते नमः एतदथर्वशीर्षा योजितस्य ब्रह्मं भयाकल्पत् सर्वदा सर्वविघ्न सर्वतः सुखमिदत् स पंचमहापापात् प्रमुचित सायं ध्यान दिवसकृतं पापं नाशयति प्रातः ध्यान रात्रिकृतं पापं नाशयति सायं प्रातः प्रयोजन पाप भवति सर्वात्र ध्यान पविघ्न भवति धर्मार्थी कामोक्षं च विन्दति इदमथर्वशीर्षाण देयं यदि मोदसत् पापयान भवति सहस्रवर्तनाति यं यं कामदिते तं तं न साधयत अनेन गणपति विवचित स्वाग्मे भवति चातुर्थमणसंजप्ति सविधवान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादवरं विद्यातनं अनविवेति कदाचिन्निति यो ध्रुवकार्यजित् स्वैषपमो भवति अलार्जित सैषवान् भवति समेधवान् भवति बोधक सहस्रणे च स्वाञ्चितुलमाप्नोति यः साध्यस्मिद्ग्रहे सर्वं लभते अष्टो ब्राह्मणाः सम्यग्रहीत्वा सूर्यवर्चस्सु भवति सूर्यग्रहमाणिदं प्रतिमासनिगुहा जप्ता शुद्धमन्त्र भवति महाविघ्नात् प्रमुचित महादोषात् प्रमुचित महापापात् प्रमुचित सर्वविध भवति एवं वेद इत्युपनिषदः ओम सहनावतु सोनमुनोक्तु सविरं कर्वावहै तेजस्विनावधिमस्तु महाविद्विषां शांति शांति शांति। श्री गणपति अथर्वशीर्षं हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यमच्मरुतमच्मि त्वं वक्तारमो श्रोतारमो दातारमो धातारमो अवाणुषाणमो शिष्यमो वज्रदातौ पुरस्तातौ उत्तरातौ दक्षिणदातौ चोद्वततौ उद्धरातौ सर्वतमां पायि पायि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्मः त्वं सच्चिदानन्दद्वितीयस्त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वस्तस्यति सर्वं जगदिदं त्वलयमेषसति सर्वं जगदिदं प्रत्यति त्वं भूमिरापयणलोभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारस्य द्वयस्य नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वं गणादिं पूर्वमुच्चारं वर्णादिं तन्त्रमनुस्वरः परतरः अर्धन्दुल्सितं तारेण नृत्यं ततो मनुस्वरूपं गकारपूर्वरूपम् अकारमधुरूपम् अनुस्वारचन्द्रूपं बिन्दुरुत्रूपं नादः सन्धानं सहितसन्धिः शैषा गणेश विद्या गणपुरुषाणि चरित्र गायत्री छन्दा गणपति देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्रं पाशमुं कुशधारिणं रथं च वर्धमस्ते विपणं मूषकद्विजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालुप्तिङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं जगत्कारमूर्छितम् आविर्भूतं च सृष्टादिपति पुरुषात् प्रमेयं ध्यायते नित्यं स योगी योगिनामुरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशिने शोषिताय वरदमूर्ते नमः एतदथर्वशीर्षा योजितस्य ब्रह्मभयाकल्प सर्वथा सुखमिदः सर्वविघ्नबाधते स पंचमहापापात् प्रमुचित सायं ध्यान दिवसकृतं पापं नाशयति सायं प्रातः प्रयोजनः पाप भवति सर्वात्र ध्यान पविघ्न भवति धर्मार्थी कामोक्षं च विन्दति इदमथर्वशीर्षाण देयं योधि मोदस्थ पापयान भवति सहस्रवर्तनाति यं यं कामदिते तं तं न साधयत अनेन गणपति विवचित स्वाग्मे भवति चातुर्थमणसंजप्ति विद्यवान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादवरं विद्यातं कदाचिन्निति यो ध्रुवकार्यजित् स्वैषपमो भवति अलार्जित सैषवान् भवति समेधवान् भवति मोदक सहस्राणि च स्वाञ्चितुलमाप्नोति यः साध्यस्मिद्ग्रहे सर्वं लभते अष्टो ब्राह्मणाः सम्यग्रहीत्वा सूर्यवर्चस्सु भवति सूर्यग्रहमाणिदं प्रतिमासनिगुहा जप्ता शुद्धमन्त्र भवति महाविघ्नात् प्रमुचित महादोषात् प्रमुचित महापापात् प्रमुचित सर्वविध भवति एवं वेद इत्युपनिषदः ओम सहनावतु सोनमुनोक्तु सविरं कर्वावहै तेजस्विनावधिमस्तु महाविद्विषां शांति शांति शांति।
श्री गणपति अथर्वशीर्षम हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं कलितं ब्रह्मासि त्वं साक्षादात्मासि नित्यमस्मि ऋतुमस्मि सत्यमस्मि अतमं वक्तारमो श्रोतारमो दातारमो धातारमो वाणीफाणमो शिशिमो पच्यतातौ पुरस्तातौ त्रातातौ दक्षिणतातौ चोर्त्वतातौ दरातात सर्वतमां पायी पायी संतात त्वमांगमस्त्वं चिन्मयः आनन्दमस्त्वं मम्यः त्वं सच्चिदानन्ददित्यस्त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयसि सर्वं जगदिदं तत्त्वजाति सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं त्वलयमयशसति सर्वं जगदिदं त्वप्रत्ययति त्वं भूमिरापणलेन तुम चत्वारि वाक्पदान तुम गुणत्रयातीता तुम देहत्रयातीता तुम कालत्रयातीता तुम मूलधारसिद्धिर्षि नित्यं तुम ब्रह्मा तुम विष्णुस्त्वं रुद्रस्त्वं इंद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मं भूर्भुवस्त्वं गणादिं पुरीयमुच्चारं वर्णादिं तदन्तरम् अनुस्वरः परतरः तारण्युद्धमितं मनुस्वरूपं गकारपूर्वकमकार मधुरूपम् अनुस्वारचन्द्रूपम् इन्दुरुद्रूपं नादा संधानं सहितसन्धिहा शैषा गणेशपिता गणपुरुषाणि चरित्र गायत्री चंदा गणपति देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं पूषितारं रदं वर्धमस्य विबणं मूषकद्विजनं रक्तं लंबोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धालुप्तिंगं रक्तपुष्पे सुविजितं भक्तानुकंपनं जगत्कारमूर्छितम् आविर्भूतं च सृष्टादपकृतपुरुषात् परमेवं ध्यायते नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तस्तु लंबोदराय गदन्ताय विघ्नाशिने शिवसुताय वरदमूर्ते नमः एतदर्थवैशिष्याय योदितस्य ब्रह्मभूयः कल्पते सर्वतः सुखमेतः सर्वविघ्नबाधस्य पञ्चमहापापात् प्रमुच्यते सायं ध्यानदिवसकृतं पापं नाशयति सायं प्रतः प्रायुज्यो न पापो भवति सर्वात्र ध्यानविघ्नो भवति धर्मार्थी कामोक्षं च विन्दति इदमथर्वशिष्याय देयं यदि महदसति स पापी अनुभवति सहस्रवर्तनाति हम यम कामधीते तम तमने साधेत अनेन गणपति विभूषित स्वाग्नि भवति चातुर्तमने संजप्ति स विद्वान भवति इत्यर्थवर्णवाक्यं रमोवादेवरं विदातं कदाश्नेति योदुर्वकारी ज्योति स वैश्वकोमो भवति अलार् ज्योति सैशिवान भवति स मेधावान भवति मोदक सहस्राणि स्वांचित फलमाप्नोति यः साध्यस्मिद्भिरजित सर्वं लभते आशु ब्राह्मणः सम्यक् रहितो सूर्यवर्चस् भवति सूर्यग्रहमानदं प्रतिमासनि गुहा जप्ता शुद्धमन्त्र भवति महाविघ्नात् प्रमुचित महादोषात् प्रमुचित महापापात् प्रमुचित सर्वविध भवति एवं वेदेति निपता ओम सणावतु सनोपुनोक्तु सव्रयं कर्वावे तेजस्विनावधिमस्तु मा विद्विषां शांति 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 श्री गणपति अथर्वशीर्षम हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कलितं ब्रह्मासि त्वं साक्षादात्मासि नित्यमस्मि ऋतुमस्मि सत्यमस्मि अवतमं वक्तारमो श्रोतारमो दातारमो धातारमो वाणीषाणमो शिशिमो पच्यतातौ पुरस्तातौ त्रातातौ दक्षिणतातौ चोर्त्वतातौ दरातातौ सर्वतमां पायि पायि संता त्वमांगमस्त्वं चिन्मयः त्वमानन्दमयस्त्वं रम्यः त्वं सच्चिदानन्ददित्यसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयमय विज्ञानमयसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वस्तष्टति सर्वं जगदिदं त्वलयमयशसति सर्वं जगदिदं प्रत्ययति तुम भूमिरापणलेन तुम चत्वारि वाक्पदान तुम गुणत्रयातीता तुम देहत्रयातीता तुम कालत्रयातीता तुम मूलधारसिद्धिर्षि नित्यं तुम ब्रह्मा तुम विष्णुस्त्वं रुद्रस्त्वं इंद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मं भूर्भुवस्त्वं गणादिं पुरीयमुच्चारं वर्णादिं तदन्तरम् अनुस्वरः परतरः हृदयन्दुल्सितं तारण्युद्धमितं मनुस्वरूपं गकारपूर्वकम् अकारमधुरूपम् अनुस्वारचन्द्रूपं मेन्दुरुद्रूपं नादा संधानं सहितसन्धिहा शैषा गणेशविद्या गणपुरुषाणि चरित्र गायत्री छन्दा गणपति देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं पूषितारिणं रदं च वर्धमस्ते विबणं मूषकद्विजनं रक्तं लंबोदरं शूर्पकर्णकं रक्तवस्त्रं रक्तगन्धालुप्तिंगं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनां जगत्कारेण मूर्छितम् आविर्भूतं च सृष्टादपकृतपुरुषात् परमेवं ध्यायते नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तस्तु लंबोदराय गदन्ताय विघ्नाशिने शिवसुताय वरदमूर्ते नमः एतदर्थवैशिष्याय योदितस्य ब्रह्मभूयः कल्पते सर्वतः सुखमेतत् सर्वविघ्नबाधस्य पञ्चमहापापात् प्रमुच्यते सायं ध्यानदिवसकृतं पापं नाशयति प्रातर्ध्यान रात्रिकृतं पापं नाशयति सायं प्रतः प्रायुज्यो न पापो भवति सर्वात्र ध्यानोपयुक्तं भवति धर्मार्थी कामोक्षं च विन्दति इदमथर्वशीर्षाय देयं यदि मोदसति स पापी अनुभवति सहस्रवर्तनात् यं कामधीते तं तमनेन साधेत अनेन गणपति विभूषित स्वाग्नि भवति चातुर्थमने संजप्ति स विद्वान् भवति इत्यर्थवर्णवाक्यं ब्रह्मवादेवरं विदातं कदाश्नेति योदुर्वकारी ज्योतिष वैश्वकोमो भवति यलार् ज्योतिष शिवान् भवति स मेधावान् भवति मोदक सहस्राणि च स्वांचित फलमाप्नोति यः साध्यस्मिद्भिरजते सर्वं लभते अष्टु ब्राह्मणः सम्यक् रहितो सूर्यवर्चस् भवति सूर्यग्रहमानदं प्रतिमासनि गुहा जप्ता शुद्धमन्त्र भवति महाविघ्नात् प्रमुचित महादोषात् प्रमुचित महापापात् प्रमुचित सर्वविध भवति एवं वेदयितुं निपता ओम सनावतु सनोभुनोक्तु सवर्यं कर्वावहे तेजस्विनावधिमस्तु मा विद्विषा ओम शांति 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 परम परम महाशांति शुभं भवतु।